నాకు ఇల్లంతా అటు ఉందో నేను అర్థం కాదు ఇక్కడ అనుకోని ఒక్కసారి प्रणोदेवी सरस्वती सरस्वती देवता जो नमः धूपदी परिवेद्य फलदाम्बूल अय्य भूगै परियदि बाहुजाना हेतुं परिवादमानः तस्तमाविष्टो वैद्यविद्वान् कुमारकुमागुं संपरिवादिष्टुलः याङ्गोर्यासनी वालियानागाया सरस्वती इन्द्राणी वक्कौदयान्नानि सस्तये कुमावलेपनं लोकयामि सुमङ्गलीर्यं भगवान् सौभाग्यवत्यै दत्तायाधात्तं निपरेण द्रव्याणीं समर्पयामि पुष्पवान् प्रजावान् वसुवान् भवते पुष्पवान् प्रजावान् वसुवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवते यो अग्निरायतनं वेद आयतनवान् भवते आयतनवान् भवते योपामायतनं वेद आयतनवान् भवते